ठे लोपो अकद्रुवाः इति सूत्रम् अभवत्। एतत् सर्वम् अभवत्। किञ्चित् एकनिमेषः। एतत् सर्वम् अभवत् न? अहं बहु पृष्ठतः अस्मि इति मन्ये। एतत् सर्वम् अभवत्। रैट् ओके। यनिनोश्च अभवत्। कपिबोधात् अङ्गिरसे अभवत्। स्लुक् स्त्रियां त्रैगर्ते शिवादिभ्यो अण्ण औ कन्यायाः कनीनः विकर्णशृङ्ग अतः पीलाय अभवत् न एतत् सर्वम्? आम्। इतः करणीयम्। अस्तु। गृष्ट्यादिभ्यश्च इति सूत्रम्। गृष्ट्यादिभ्यश्च इति सूत्रं तत्र। गृष्ट्यादिभ्यश्च इत्यत्र किमस्ति वदतु एकवारम्। गृष्ट्यादिगणे पठितेभ्यः शब्देभ्यः धञ् भवति। एकनिमेषः। गृष्ट्यादिगणे पठितेभ्यः शब्देभ्यः किं भवति? एभ्यः ठञ् प्रत्ययः स्यात्। एभ्यः ठञ् प्रत्ययः स्यात् इति। अर्थात् एभ्यः ठञ् गृष्ट्यादिभ्यश्च इति सूत्रम्। गृष्ट्यादिभ्यश्च गृष्ट्यादिभ्यः च इति द्विपदं सूत्रम्। गृष्ट्यादिभ्यः इति द्विपदं सूत्रम्। तत्र किम् अनुवर्तते? ठञ् इति अनुवर्तते। ठञ् इति अनुवर्तते। तर्हि किं भवति? गृष्ट्यादिगणे पठितशब्देभ्यः अपत्ये अर्थे ठञ् प्रत्ययः भवति इत्यर्थः। अण् प्रत्ययस्य तथा ठक् प्रत्ययस्य च अपवादः एषः। तत्र अण्ठकोरपवादः इति। तत्र किमस्ति? गृष्टि, हलि, बलि, कुठि, अगस्ति, मित्रयु एते गृष्ट्यादयः। गृष्ट्यादि शब्दे के सन्ति? के सन्ति? गृष्टि, हलि, बलि, कुठि, अगस्ति, मित्रयु एते गृष्ट्यादयः इति। अत्र अन्त्ययोः ऋषित्वाद अण् ऋष्यन्तकवृष्टिगुरुभ्यश्च इति सूत्रेण अण् प्रत्ययः भवितुमर्हति। अन्त्ययोः इत्युक्ते अगस्ति अनन्तरं मित्रयु। अगस्ति महोदयस्य अपत्यस्य सुखम् अस्ति वा इति इदानीम् इतः कर्तुं शक्नोति भवति। किमस्ति तत्र? शब्दः कः अस्ति? गार्ष्टेयः इति भवति। यदि गार्ष्टेयः इव भवति चेत् आगस्तेयः इति भवति। अगस्तेः अपत्यं पुमान् आगस्तेयः इति भवति। तर्हि तत्र पश्यतु, गृष्टि, हलि, बलि, कुठि, अगस्ति, मित्रयु एते गृष्ट्यादयः शब्दाः। अत्र अन्त्ययोः ऋषित्वाद अण् भवति। तद् अणं बाधित्वा ठञ् प्रत्ययः भवति। अन्येभ्यस्तु इदश्च अनिञः इति ठक् प्राप्तिः इति। अस्तु, तत्र एवमस्ति। तत्र उदाहरणम् अस्ति तत्र गार्ष्टेयः इति। गार्ष्टेय शब्दस्य अर्थः वस्तुतः किञ्चित् एवमस्ति। या प्रथमप्रसूता भवति गौ इति सकृत्प्रसूता गौ इत्यर्थे गृष्टिशब्दः। तस्य सन्तानमस्ति गार्ष्टेयः। यदि पश्यतु, मानुषेषु अपि एवं प्रयोगः अस्ति। मनुष्येपि एवं शक्यते। यः प्रथमापत्यं भवति सः गार्ष्टेयः अस्ति। अर्थात् गृष्टि नाम सकृत्प्रसूता मानुषी गृष्टि।
गौ इति अर्थः अस्ति मनुष्येषु अपि प्रयुज्यते। पश्यतु अत्र सकृत् प्रसूता मानुष्यादिरपि गृष्टि न तु गौरेव, न तु गौरेव। गावः एव तथा नास्ति। यदि काचित् महिला प्रथमवारं तस्याः प्रसूतिः अभवत् सापि गृष्टिः अस्ति, सापि गृष्टिः अस्ति। तर्हि तत्र किमस्ति, गृष्टि इति अस्ति। अनन्तरं किं, गृष्टेः अपत्यं, गृष्टेः अपत्यं गार्ष्टेयः इति रूपं भवति। अर्थात् सकृत् प्रसूतायाः गावः वा मानुष्याः वा अपत्यम् इत्यर्थः। अत्र किं भवति, गृष्टिशब्दात् ढ प्रत्ययः, ढञ्, गृष्टिशब्दात् ढञ्, ञकार इत्, आदिवृद्धि, गार्ष्टि, तदनन्तरं पुनः एय आदेशः। तर्हि गार्ष्ट एय, गार्ष्ट एय, यस्य चैत्य अकारलोपे गार्ष्टेय इति शब्दः। गार्ष्टेय इति शब्दः भवति तत्र। गार्ष्टेयः, गार्ष्टेयः इति शब्दः एवं तत्र अस्ति। तत्र किमस्ति पुनः किमपि वक्त, मित्रयोः अपत्यम् इति, मित्रयोः अपत्यम् इति। अनन्तरं ऋषि अणिप्राप्ते, ऋषि अणिप्राप्ते इत्युक्ते मित्रयु इति शब्दः। मित्रयु इति शब्दस्य मित्रयोः अपत्यम् इत्यर्थे किं भवति, ऋषि अणिप्राप्ते ठञ्, ऋषि अणिप्राप्ते इत्युक्ते ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रेण अण् प्रत्यये प्राप्ते ठञ् प्रत्ययः इत्यर्थः। एवं मित्रयु शब्दस्य विषये इतोपि किञ्चित् विवरणमस्ति। तेन कारणेन तावदुक्त्वा अग्रे गच्छति। अत्र मित्रयु इति शब्दः, मित्रयु इति शब्दस्य विषये अग्रे प्रतिपादयति। मित्रयु, तेन कारणेन इदानीम् अत्र अधिकविवरणं नास्ति, वयम् अग्रे गच्छामः, अग्रे तस्य पूर्णविवरणं भवति। केकय मित्रयु प्रलयानां यादेरियः इति सूत्रम्। किं सूत्रम्? केकय मित्रयु प्रलयानां यादेरियः। एवं एवं तत्र किमस्ति, केकय मित्रयु प्रलयानां यादेः इयः इति। यादेः इयः तद्धितप्रग्रहणं, तद्धितशब्दः अनुवर्तते। तद्धितेष्वचामादेः इति सूत्रात् तद्धितग्रहणम् अनुवर्तते। अचो यिणिति, यिणिति किति च इति सूत्रद्वयात् नीति नीति किति, किति च। नित्त नित्त कित्त च तद्धिते परे इत्यर्थः। नीति नीति किति च तद्धिते परे किं भवति, येषां यकारादेः इयादेशः स्यात्, येषां यकारादेः इयादेशः स्यात्। तत्र किं भवति, तत्र यादेः इति इयादेशः भवति इति। शब्दत्रयं, के शब्दाः, केकय, मित्रयु, प्रलय इति शब्दत्रयं। तर्हि एतेभ्यः शब्देभ्यः, एतेषां शब्दानां येषां किं भवति, यकारादेः, अर्थात् एतेषां यत्र यकारः अस्ति, नित्य नित्य तत्र केकय मित्रयु प्रलय इन शब्दों के तत्र अंगे य अनन्तरं य अनन्तरभागस्य यकारादिभागस्य तदेव यकारादेः इति। यथा उदाहरणं केकय इति शब्दः। तर्हि केकय इति शब्दस्य य अ वर्णद्वयं, य अस्ति अनन्तरं अकारः अपि अस्ति, यादि। तर्हि तस्य स्थाने कः आदेशः भवति,
इय इति आदेशः भवति इय मित्रयु इति अस्ति मित्रयु इति अस्ति चेत् यु इत्यस्य स्थाने इय आदेशः भवति इय तर्हि मित्र मैत्रेय भवति मैत्रेय एवं प्रलय शब्दः प्रलय शब्दस्य अपि एवमेवं भवति तत्रापि यकारस्य स्थाने इय भवति प्रालेय इति शब्दः भवति तस्य विषये अग्रे वदति अर्थ इयादेशः भवति तत्र किं किमस्ति येषां यकारादेः इयादेशः स्यात् नीति नीति इति च तद्धिते परे इति अस्ति तत्र तत्र विशेषतया किम् आदेशे यकाराद् अकार उच्चारणार्थः तत्र आदेशे यकाराद् अकार उच्चारणार्थः केकयस्य अपत्यं स्त्री पश्यतु केकयस्य अपत्यं स्त्री कैकेयी केकयस्य अपत्यं स्त्री कैकेयी तत्र एवं भिन्न शब्दाः सन्ति एवं पश्यामः वयम् अग्रे अग्रे सर्व उदाहरणानि आयान्ति तत्र मित्रयु शब्दाद् मैत्रीकया श्लाघते मित्रयोर्भाव इत्यर्थे गोत्र एवमेवं प्रलयादागतं प्रालेयम् एवं अण्ण इति अत्र सर्वत्र यादेः इयादेशः इति उदाहरणानि एतस्य उदाहरणानि अग्रेपि भवन्ति तत्र यदा पश्यतु कैकेयस्य अपत्यं स्त्री कैकेयी अन्यप्रत्ययः भवति केकय अन्य तर्हि केकय अ इति भवति चेत् तत्र केकय इति भवति अन्य नित् अनन्तरं यकारादि इय आदेशः भवति तर्हि केक इय आदिवृत्ति कैक इय गुणः कैकेय कैकेय शब्दः प्रातिपदिकं भवति स्त्रीत्व विवक्षायां पुनः प्रत्ययः भवति कः प्रत्ययः अन्य अस्ति खलु टिट्ठाणन्य टिट्ठाणन्यद्वयसज्जग्नस्मात्रचिति गीत तर्हि कैकेयी इति रूपं भवति कैकेयी इति रूपं भवति तत्र तर्हि वयं पश्यामः अग्रे अन्य शब्दान् वयं सन्दर्भानुसारम् अग्रे अग्रे भवन्ति तदा वयं चर्चां कुर्मः केवलम् उदाहरणाय एतत् कैकेयी इति शब्दम् उक्तवान् कैकेयी शब्दः अपि भवतां बहु परिचितः शब्दः इति कृत्वा कैकेयी शब्दस्य व्युत्पत्तिं दर्शितवान् केकय इति शब्दात् कैकेयी अग्रिमं सूत्रं दाण्डिनायन हास्तिनायन आधवर्णिक जैक्ष्म्याशिनेय वाशिनायनि प्रौणहत्य धैवत्य सारवैक्ष्वाग मैत्रेय हिरण्मयानि इति सूत्रम् दीर्घं सूत्रमस्ति तथा किमपि नास्ति तत्र सर्वं निपात्यते सर्वाणां शब्दानां निपातनमस्ति तेन प्रक्रिया विषयः अत्र तु नास्ति दाण्डिनायन हास्तिनायन आधवर्णिक जैह्माशिनेय वाशिनायनि भ्रौणहत्य धैवत्य सार वैक्ष्वाग मैत्रेय हिरण्मयानि इति एते शब्दाः एतानि निपात्यन्ते इत्युक्ते तत्र एतेभ्यः एते शब्दाः निपात्यन्ते यदा दण्डिन् इति शब्दः दण्डिन् अथवा हस्तिन् इति नडादिगणे भवन्ति एते शब्दाः नडादिगणः दण्डिन् शब्दः हस्तिन् शब्दः इत्यादि नडादिगणे भवति तेन नडादिभ्यः फक् वयं तत्र शब्दस्य आयनादेशः तेन किं भवति तत्र नस्तद्धिते इति अत्र न भवति इति निपातितं तत्र अन्यथा आयन भवति चेत् नस्तद्धिते इति इन् तस्य लोपः भवितुमर्हति दण्डिन् इत्यस्य इन् तन्न भवति अत्र दण्डि
दाण्डिनायन इति भवति। दण्डिन आयन आदिवृद्धि दाण्डिन आयन दाण्डिनायन दण्डिनः अपत्यम् दण्डिनः अपत्यम् इति दाण्डिनायनः। अधर्वन् इति शब्दः अधर्वन् आधर्वणिकः इति शब्दः अधर्वन् इति शब्दः वसन्तादिगणः भवति अग्रे वसन्तादिगणः तस्मिन् गणे पठितः शब्दः एषः वसन्तादिगणे पठितः शब्दः अधर्वन् इति शब्दः। तर्हि वसन्तादिभ्यः ठक् इति अस्ति वसन्तादिभ्यः ठक् ठक् प्रत्ययः अस्ति तर्हि अधर्वन् इति शब्दात् ठक् प्रत्ययः भवति। ठक् प्रत्ययस्य इक आदेशः भवति ठस्येकः ठक् प्रत्ययस्य किं भवति इक आदेशः ठस्येकः ठस्येकः। तत्र अधर्वन् इति शब्दात् इक अधर्वन् इक तत्र वस्तुतः टी लोपः भवितुम् अर्हति टेः इति लोपः भवितुम् अर्हति परन्तु अयं लोपः अत्र न भवति। तत्र टी लोपः न भूत्वा अधर्वन् इति नादशब्दः नस्तद्धिते इति सूत्रेण तत्र टी लोपः भवितुम् अर्हति तर्हि टेः लोपः अत्र न भवति तेन कारणेन तदेव निपातनस्य महत्त्वं। तर्हि अधर्वन् इक अधर्वनिक आदिवृद्धि आधर्वनिक नकारस्य णत्वम् आधर्वणिक इति शब्दः भवति आधर्वणिक। अधर्वणः अपत्यम् इत्यर्थे आधर्वणिक इति शब्दः। एवं जैह्माशिनेयः जैह्माशिनेयः शुभ्रादिगणे पठितः शब्दः जिह्माश शब्दः जिह्माश शब्दः कुत्र पठितः शुभ्रादिभ्यश्च ठक् प्रत्ययः भवति ठक् प्रत्ययः भवति तर्हि जैह्माशिनेय इति रूपं भवति आदिवृत्तिः भवति इ आदेशः ए आदेशः भवति जैवाशिन एय जैह्माशिनेय इति शब्दं भवति। जैह्माशिन् जिह्माशिन् इति शब्दः भवति खलु क्षम्यतां जिह्माशिन् इति शब्दः जिह्माशिन् तस्य अपत्यं जैह्माशिनेयः जिह्माशिन् इति शब्दः तस्य अपत्यं जैह्माशिनेयः। वाशिनायनि इति शब्दः वाशिनायनि फिञ् प्रत्ययः भवति फिञ् वाशिन् इति शब्दः वाशिन् वाशिनः अपत्यं फिञ् प्रत्ययः फ आयन आयनि इति भवति फिञ् प्रत्ययस्य स्थाने आयन आदेशः आयनि इति भवति आयनि इकारान्त शब्दः। तर्हि आदिवृद्धि वै तर्हि वै वैशिनायनि इति भवति वैशिन आयनि वैशिनायनि कस्य अपत्यम् इत्यर्थः वाशिन् वाशिन् वाशिनः अपत्यं वाशिनायन वाशिनः अपत्यं वाशिनायनः। भ्रूणहन् इति शब्दः धावन् इति शब्दः
क्षम्यतां धीवन् धीवन् इति शब्दः भ्रूणहन् धीवन् तत्र शन्य प्रत्ययः भवति तत्र त इति एकः आदेशः विधा तत्र निपात्यते पश्यतु भ्रूणहन् शन्य शन्य मध्ये य इति अवशिष्यते षकारः लुप्यते ञकारः लुप्यते भ्रूणहन् य नकारस्य स्थाने तकारः निपात्यते तर्हि भ्रूणहत् य भ्रूणहत् य आदिवृद्धि प्रत्ययः ञित् अस्ति खलु आदिवृद्धि शन्य प्रत्ययः आदिवृद्धि भ्रूणहत्य धीवन् इति शब्दात् एवमेवं दैवत्यम् इति शब्दः दैवत्य भ्रूणहत्यं दैवत्यं पुनः कः शब्दः अस्ति सारवम् इति शब्दः अस्ति सारवं नाम सरयू इति अस्ति खलु नदी सरयू तस्याः जलं सारवम् तस्य सरयू इति शब्दः सरयुवाः जलम् इति सारवम् तत्र सरयू शब्दस्य यू इत्यस्य स्थाने वकारः निपातितः अण् प्रत्ययान्तः शब्दः सरयू अण् सरयू अण् सारयू अण् सारयू अण् यू इत्यस्य स्थाने वकारः निपात्यते यू इत्यस्य स्थाने वकारः निपात्यते सारव अ यस्य दिच इति अकारलोपः सारव अ सारव तत्र नपुंसकलिङ्गे सारवम् इति रूपं भवति सारवम् अग्रिममस्ति ऐक्ष्वाकः ऐक्ष्वाकः इक्ष्वाकोः अपत्यम् इक्ष्वाकोः अपत्यम् ऐक्ष्वाक तत्र किं भवति ऐक्ष्वाकु पर्यन्तं जानन्ति भवन्तः अन्यप्रत्ययान्तः शब्दः जनपदशब्दात् क्षत्रियाद् अन्य जनपदशब्दात् क्षत्रियाद् अन्य इति अन्यप्रत्ययः इक्ष्वाकु अन्य आदिवृद्धि ऐक्ष्वाकु अन्य तत्र किं भवति उकारस्य लोपः भवति अन्यथा किं भवितुमर्हति ऐक्ष्वाकवः इति भवितुमर्हति कारणम् ओर् गुणः इति सूत्रेण गुणः भूत्वा अवादेशः भूत्वा ऐक्ष्वाकवः इति रूपं भवितुम् अर्हति परन्तु न भवति किमर्थं तत्र निपातितः उकारस्य लोपः निपातितः उकारलोपः निपातितः उकारलोपः निपातितः तर्हि ऐक्ष्वाक इति भवति अण् प्रत्यय ऐक्ष्वाक अ ऐक्ष्वाक ऐक्ष्वाकः इति रूपम् ऐक्ष्वाकः अग्रिमं किमस्ति मैत्रेयः मित्रयु मित्रयु इत्यस्य सन्तानं मित्रयु इत्यस्य सन्तानं ठञ् प्रत्ययः पूर्वसूत्रेण दृष्ट्यादिभ्यश्च ठञ् प्रत्ययः मित्रयु
ठा स्थाने एय आदेशः मित्रयु एय अत्र किं भवति वस्तुतः पूर्वसूत्रेण इय भवितुम् अर्हति केकय मित्रयु प्रलयाश्च इति सूत्रेण तत्र अन्तिम यादि यु इत्यस्य स्थाने इय भवितुम् अर्हति परन्तु अनेन सूत्रेण तत्र निपात्यते किं निपात्यते वो यु का लोप निपातन क्रिया यु लोपः निपातितः तत्र तेन किं भवति मित्र एय आदिवृद्धि मैत्र एय यस्य इति च इति अकारलोपः मैत्र एय मैत्रेय इति रूपं भवति इय भवितुमर्हति परन्तु तस्य इय किं भवति अनेन तत्र निपातितः बाधितः भवति तर्हि मैत्रेय इति शब्दः भवति हिरण्मयानि हिरण्मय हिरण्मय इति शब्दः हिरण्यस्य विकारः हिरण्मयः हिरण्य शब्दः तस्मात् मयट् मयट् प्रत्ययः सर्वं मयट् प्रत्यय इत्यादिकं वयम् अग्रे पठामः मयट् प्रत्ययः हिरण्य मयट् मय हिरण्यमय हिरण्यमय शिवली राइट माइक म्यूट कृतं राइट अग्रे गच्छामः तर्हि हिरण्यमय तत्र यकारस्य संज्ञालोपः सॉरी यकारस्य अनेन सूत्रेण किं भवति निपातितः लोपः तर्हि हिरण्मय